श्रीमद्वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोगानुत्पादनीयध्यायः। श्लोकः शुक्रात् तत्श्रवणं गुह्यवेदनाश्वयदुज्वराः हृद्व्यथा मूत्रसङ्गाङ्गभङ्गवृद्ध्यश्मषण्डता। समासः तत्श्रवणं तस्य श्रवणं तत्पुरुषसमासः। गुह्यवेदना गुह्या च सा वेदना च तत्पुरुषसमासः। गुह्यवेदनाश्वयदुज्वराः गुह्यवेदना च श्वयतु च ज्वराः च द्वन्द्वसमासः। हृद्व्यथा मूत्रसङ्गाङ्गभङ्गवृद्ध्यश्मषण्डता। हृद्व्यथा च मूत्रसङ्गः च अङ्गभङ्गः च वृद्धिः च अश्मा च षण्डता च द्वन्द्वसमासः। हृद्व्यथा हृदिः व्यथा तत्पुरुषसमासः। मूत्रसङ्गः मूत्रस्य सङ्गः तत्पुरुषसमासः। अङ्गभङ्गः अङ्गानां भङ्गः तत्पुरुषसमासः। सन्धिः शुक्रात् तत्श्रवणं शुक्रात् प्लस् तत्श्रवणं जस्त्व प्लस् चर्त्व सन्धि जलां जशोन्ते करी च। श्रवणं प्लस् गुह्यवेदनाश्वयदुज्वराः अनुस्वारसन्धि मोनुस्वारः। अन्तलिङ्गविभक्तिवचनानि शुक्रात् अकारान्त नपुंसकलिङ्ग पंचमी विभक्ति एकवचनं। तत्श्रवणम् अकारान्त नपुंसकलिङ्ग प्रथमा विभक्ति एकवचनं। गुह्यवेदना आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। श्वयदुज्वराः आकारान्त पुल्लिङ्ग प्रथमा विभक्ति बहुवचनं। हृद्व्यथा आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। मूत्रसङ्गः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। अङ्गभङ्ग अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। वृद्धिः उकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। अश्मा नकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। षण्डता आकारान्त स्त्रीलिङ्ग प्रथमा विभक्ति एकवचनं। प्रत्यय षण्डता षण्ड प्लस् तल् प्रत्यय। पदार्थ शुक्रात् फ्रम् सीमन suppression. तत्श्रवणं it's ejaculation. गुह्यवेदना pain in the hidden parts. श्वयतु testicular edema. ज्वराः fever. हृद्व्यथा pain in heart. मूत्रसङ्गः obstructive uropathy. अङ्गभङ्गा body pain. वृद्धिः hydrocele. अश्मा prostatic calculi. षण्डता impotency. अन्वय शुक्रात् विद्यारितात् तत्श्रवणं गुह्यवेदनाश्वयदुज्वरा हृद्व्यथा मूत्रसङ्ग अङ्गभङ्ग वृद्ध्यश्मषण्डता च स्युः। अर्थः ejaculation reflects when voluntarily controlled results in seminal exudation, pain along perineal region, testicular edema, fever, epigastric distress, obstructive uropathy, body pain, hydrocele, prostatic calculi and impotency. धन्यवादः।